तस्मै राज्यं च कोशं च ददात्येव वशं गतः। रहस्य नाम साहस्रं यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्येल्लोकत्रयं मुने। यस्त्विदं नाम साहस्रं सकृत् पठति भक्तिमान् तस्य ये शत्रवस्तेषां निहन्ति शरभेश्वरः। यो वाभिचारं कुरुते नाम साहस्रपाठके निर्वर्त्य तत्क्रियां हन्यात् तं वै प्रत्यङ्गिरा स्वयम्। ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम् तानन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः। धनं यो हरते चोरै नाम साहस्रजापिनः यत्र यत्र स्थितं वापि क्षेत्रपालो निहन्ति तम्। विद्यासु कुरुते वादं यो विद्वान्नाम जापिना तस्य वाक्स्तम्भनं सद्यः करोति न कुलेश्वरी। यो राजा कुरुते वैरं नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरेत् स्वयम्। यः पठेन्नाम साहस्रं षण्मासं भक्तिसंयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नरः भारती तस्य जिह्वाग्रे रङ्गे नृत्यति नित्यशः। यस्त्वेकवारं पठति पक्षमात्रमतन्द्रितः मुह्यन्ति कामवशगा मृगाक्ष्यस्तस्य वीक्षणात्। यः पठेन्नाम साहस्रं जन्म मध्ये सकृन्नरः तद्दृष्टिगोचराः सर्वे मुच्यन्ति सर्वकिल्बिषैः। यो वेत्ति नाम साहस्रं तस्मै देयं द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन। श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पात्रं विदुर्बुधाः। तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः। पशुतुल्यः स विज्ञेयस्तस्मै दत्तं निरर्थकम् परीक्ष्य विद्या विदुषस्तेभ्यो दद्याद्विचक्षणः। श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते देवता ललिता तुल्या यथा नास्ति घटोद्भव। रहस्य नाम साहस्रतुल्या नास्ति तथा स्तुतिः लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम् समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भव।